तर्हि पश्यतु यथा पूर्वं सावयव पुरुषमूर्तिः अवयवक्रमेण विज्ञाता। पुरुषस्य मूर्तिः सः अवयवक्रमेण विज्ञाता। एकैक अवयवरूपेण पूर्वमेव विज्ञाता भवति विज्ञाता मूर्तिः। पश्चात् एकबुद्धिविषया, तदेव यथा एकबुद्धिविषया इति। तदनन्तरं तत् पूर्णरूपेण अक्रमरूपेण तज्ज्ञानरूपेण तस्य अन्तः तिष्ठति। अर्थात् पूर्वं यथा सावयवरूपेण विज्ञाता मूर्तिः, पश्चात् एकबुद्धिविषया भवति। तदन्तः एकबुद्धिरूपेण तिष्ठति, चित्ररूपेण तस्य अन्तः तिष्ठति। मूर्त्यन्तरस्य रूपत्वं क्रमेण पटे आक्रियते। मूर्त्यन्तरस्य तत्र रूपत्वं क्रमेण इति अध्याहारः करणीयः। तत् मूर्त्यन्तरस्य पटे आक्रियते इति अस्ति, परन्तु तत्र अस्माभिः किञ्चित् स्पष्टतायै रूपत्वं क्रमेण पटे आक्रियते इति अस्माभिः स्वीकरणीयम्। तदा तस्य अर्थः किञ्चित् इतोपि स्पष्टः भवति। मूर्त्यन्तरस्य पुरुषस्य रूपत्वं क्रमेण अवयवरूपेण पटे आक्रियते। पटे आक्रियते, आक्रियते इत्युक्ते क्रमेण आकारवती क्रियते, क्रियते इत्यर्थः। तर्हि कथं प्रक्रिया? पूर्वं सक्रमत्वं, तदनन्तरम् अक्रमत्वं, पुनः सक्रमत्वम् इति शब्देपि दृश्यते इति अस्ति। अर्थात् क्रमशः यत् चित्ररचना भवति, यदा चित्ररचना पूर्णं भवति तदा तस्य क्रमः नश्यति, पूर्णं चित्ररूपेण भवति इति। अर्थात् त्रिधा भवति। बुद्धौ क्रमरहितः एकः शब्दः, उच्चारितः सक्रमः शब्दः, तस्मात् जातः अक्रमः शब्दबोधः इति त्रिधा भवति। कारण बुद्धौ अस्ति चेदेव भवति। यदि बुद्धौ नास्ति, अस्मात् शब्दात् अयमर्थम् अर्थो बोद्धव्यः इति ईश्वरेच्छा शक्तिः संकेतः। यदि तद् बुद्धौ न भवति तर्हि अवगन्तुं न शक्यते। अर्थात् सर्वेषां मनसि या भाषा, ये शब्दाः, एतत् सर्वम् अक्रमरूपेण भवन्ति इति कृत्वा अहं यदा वदामि तदा भवन्तः अवगच्छन्ति। अन्यथा किमवगच्छति? अन्यथा अवगन्तुं न शक्नोति तत् किमपि। तर्हि तेन कारणेन तत् त्रितयम् इति भवति। तस्य मनसि अस्ति इति कृत्वा तद् सावयवरूपेण सः चित्रणं करोति। पूर्णं यदा चित्रणं भवति अक्रमरूपेण भवति। एवमेव अस्माकमपि अन्तः शब्दः अस्ति, तद् वस्तुतः सावयवरूपेण यदा श्रूयते तदनन्तरं पुनः अक्रमरूपेण तत्र अवगमनं भवति। तदेव शब्दबोधः भवति। बुद्धौ क्रमरहितः शब्दः इति प्रथम स्टेप्, उच्चारितः श्रुतः क्रमसहितः शब्दः इति द्वितीयं, तस्मात् जातः क्रमरहितः शब्दबोधः इति तृतीयं। धारणम्, आलेखनं, दर्शनम् इति चित्ररचनायां। कारण प्रथमम् एकचित्रस्य धारणं भवति मनसि,
तदनन्तरं तस्य आलेखनं भवति, आलेखने क्रमः भवति, आलेखनानन्तरं किं भवति, पूर्णरूपेण तस्य दर्शनं भवति इति क्रमत्रयम्। किं किमस्ति, धारणम्, आलेखनं, धारणम्, आलेखनं, चित्रणं, दर्शनम् इति। अत्रापि एवमेव अस्ति। उच्चारणं, तत्र श्रवणं, तदनन्तरं तस्य अवतारणम्। एवं तस्य विवरणं पूर्णं जातम् इति मन्ये। अर्थात् तत्र किमस्ति, यथैक तत्र एवं भवति, तत्र पुनः पश्यामः, तद् मूर्त्यन्तरस्य रूपत्वं क्रमेण क्रमेण पटे आक्रियते। एवं त्रितयं, त्रिप्रकारकं शब्देपि वर्तते, शब्दस्य विषयेपि वर्तते इति तत्र तस्य आशयः। तर्हि तत्र यदा श्रोतुः दृष्ट्या एतत् प्रतिपादितं। यथैक तत्र यथा पुनरपि अन्वयः, यथा पूर्वं सावयवरूपेण विज्ञाता मूर्तिः पश्चात् एकबुद्धिविषयो भवति, तत् मूर्त्यन्तरस्य अर्थात् रूपत्वं क्रमेण पटे आक्रियते। एवं त्रितयं शब्देपि वर्तते इति तत्र पूर्णरूपेण तस्य अन्वयः। एतावदेव तत्र वक्तव्यमस्ति। इदानीम् एतां कारिकां वयं पठामः, तदनन्तरं तत्र अग्रिमकारिकां प्रति वयं गच्छामः। यथैकबुद्धिविषया, मूर्तिराक्रियते पटे, मूर्त्यन्तरस्य त्रितयं, एवं शब्देऽपि दृश्यते। इदानीम् अग्रिमा कारिका विशेषणं विशेष्यम् इति द्विधा वर्तते। विशेषणस्य विशेष्यं तु भवत्येव, विशेषेण विना विशेषणं तु भवति। अत्र शब्दस्य अर्थविशेषणत्वं प्रतिपादयति। अर्थात् तत्र कथम् एतयोः सम्बन्धः, शब्दार्थयोः तत्र कथं भवति, शब्दार्थयोः विशेषणविशेषभावः अस्ति इति तद् इदानीं पश्यामः वयम् एतया कारिकया कथं तस्य आचार्यः प्रतिपादनं करोति इति पश्यामः। यथा प्रयोक्तु प्राग्बुद्धिः, शब्देष्वेव प्रवर्तते, व्यवसायो गृहीतॄणाम् एवं तेष्वेव जायते। पुनरेकवारं, यथा प्रयोक्तु प्राग्बुद्धिः, शब्देष्वेव प्रवर्तते, व्यवसायो गृहीतॄणाम् एवं तेष्वेव जायते।
परिच्छेदं पश्यामः। यथा प्रयोक्तुः प्राक् बुद्धिः शब्देषु एव प्रवर्तते, व्यवसायः गृहीतॄणाम् एवं तेषु एव जायते इति तस्य पदच्छेदः। यथा प्रयोक्तुः प्राक् बुद्धिः शब्देषु एव प्रवर्तते, व्यवसायः गृहीतॄणाम् तेषु एव जायते इति अस्ति। तत्र एवं विषयः। वयम् अन्वयं पश्यामः। यथा प्रयोक्तुः बुद्धिः प्राक् शब्देषु एव प्रवर्तते इति अस्ति। प्रयोक्ता वक्ता। यथा प्रयोक्तुः उच्चारयितुः बुद्धिः, उच्चारयितुः प्राक् बुद्धिः, उच्चारयितुः प्राक् बुद्धिः अर्थात् यः शब्दस्य उच्चारणं कर्तुम् इच्छति, प्रयोक्तुः बुद्धिः भवति खलु। प्रयोक्तुः यथा प्रयोक्तुः बुद्धिः प्राक् आरम्भे उच्चारणात् पूर्वं शब्देषु एव प्रवर्तते, बोधयितुम् इष्टेषु शब्देषु एव प्रवर्तते इति अस्माभिः तत्र पूर्णविवरणं करणीयम्। तत्र वस्तुतः प्राक् इत्यनन्तरं शब्दद्वयं योजनीयं ब्राकेट्, बोधयितुम् इष्टेषु इति। बोधयितुम् इष्टेषु यथा जैसे यथा यः प्रयोक्ता भवति तस्य बुद्धि प्रथमम् उच्चारणात् प्राक् बोधयितुम् इष्टेषु, सः यद् बोधयितुम् इच्छति, सः यद् बोधयितुम् इच्छति तादृशेषु तदेव बोधयितुम् इष्टेषु शब्देषु एव प्रवर्तते। सः प्रथमं शब्दान् चिन्तयति, शब्देषु एव प्रवर्तते। एवं गृहीतॄणाम्, एवमेवं गृहीतॄणां श्रोतॄणां, गृहीतारः इति श्रोतारः, श्रोतॄणामपि व्यवसायः तेषु एव जायते। एवं गृहीतॄणामपि प्रतिपत्तये कृतः, अर्थात् यः श्रोता सः अर्थावगमनाय तदेव प्रतिपत्तये, कस्य प्रतिपत्तये? अर्थप्रतिपत्तये तस्य व्यवसायः, अर्थात् तस्य प्रवृत्तिः, तस्य व्यवसायः अपि कुत्र भवति? तेषु एव जायते, अर्थात् शब्दविषये एव भवति, उभयोरपि तत्रैव भवति। पश्यतु, प्रयोक्ता किं करोति? सः बोधयितुम् इष्टेषु इष्टेषु शब्देषु प्रवर्तते। प्रथमं सः किमपि बोधयितुम् इच्छति, तस्य इष्टेषु शब्देषु तस्य बुद्धिः प्रवर्तते। श्रोतापि एवमेव, श्रोता किं करोति? श्रोतुः अपि एवमस्ति, अर्थप्रतिपत्तये, अर्थस्य अवगमनाय तस्यापि व्यवसायः कुत्रैव भवति? शब्देषु एव भवति। तोपि एवमेव इदानीम् एषः किं वदति इति शृणोति। यदा भवन्तः अत्र उपविशन्ति, अहं यद् वदामि, प्रथमम् अहं किं वदामि? यत्किमपि मया प्रतिपादनीयमस्ति तत्र तेषु शब्देषु मम मनः प्रवर्तते। तदनन्तरं बुद्धौ मम उच्चारणात् प्राक् किं भवति? बोधयितुम् इष्टेषु शब्देषु मम बुद्धिः प्रवर्तते। एतत् प्रवर्तते इत्युक्ते अहं सर्वदा वदामि, एतत् सर्वं बै डिफाल्ट् अस्ति, एतत् सर्वं नेचुरल् अस्ति। तेन कारणेन प्रथमं मया बहुवारं विचिन्त्य उपवेष्टव्यम् इति न भवति। अन्यथा तु अद्य आरभ्य चिन्तनं करोमि, श्वः सायङ्काले एव पूर्णवाक्यानि भवन्ति, तस्य आवश्यकता नास्ति। एतदेवं सर्वदा तत् रोटेशन् मध्ये सत्वरं भवन्ति।
तस्य कृते अधिकसमयः न आवश्यकः। यदा एकवाक्यस्य उच्चारणकाले एव बुद्धौ अपर बोधयितुम् इष्टेषु शब्देषु प्रवृत्ति आरब्धा भवति। एकैकवाक्यस्य उत्तरोत्तरं बुद्धिप्रवृत्ति भवति बैक्ग्रौण्ड् मध्ये। यदा अस्माकं किं वदति, अस्माकं UPS सिस्टम् अस्ति, तत् कार्यं करोति। तेन कारणेन तत् मानिटर् मध्ये सर्वम् आगच्छति। तस्य कृते समयस्य आवश्यकता नास्ति। भवान् रैम् स्पीड् उपरि यदि यस्य तद् बुद्धौ नास्ति, तस्य समयः भवति। एकवारम् अत्र द्रष्टव्यं भवति, तत्र द्रष्टव्यं भवति, चिन्तनं भवति, एतत् भवति। यस्य तदा पूर्णं बुद्धौ अस्ति, सः तत् धाराप्रवाहरूपेण वदति। तर्हि अधिकसमयस्य आवश्यकता नास्ति। एवमेव भवन्तः किं कुर्वन्ति? भवतामपि ध्यानं कुत्र अस्ति? मया उच्चारितेषु शब्देषु। अहं मम कुत्र बुद्धिः आसीत्? बोधयितुम् इष्टेषु शब्देषु। भवतां किमस्ति? अर्थप्रतिपत्तिनिमित्तं शब्देषु। इत्र व्यवसायः भवति। अर्थात् प्रयोक्तुः अपि बुद्धिः शब्देषु एव प्रवर्तते, श्रोतुः बुद्धिरपि शब्देषु एव प्रवर्तते। तत्र सः उच्चारणाय शब्देषु प्रवृत्तिः भवति, श्रोतुः अवगमनाय शब्दे प्रवृत्तिः भवति इति तस्य आशयः। तर्हि तत्र पश्यतु एकवारं, यथा प्रयोक्तुः बुद्धिः प्राक् बोधयितुम् इष्टेषु शब्देषु एव प्रवर्तते, एवं गृहीतॄणाम् इत्युक्ते श्रोतॄणां प्रतिपत्तये कृता व्यवसायः इति प्रवृत्तिः इत्यर्थः। तेषामपि उद्यमः प्रवृत्तिः। व्यवसायः इत्युक्ते तेषाम् अर्थप्रतिपत्तिनिमित्तं यः उद्यमः, व्यवसायः तेषु एव जायते, अर्थात् शब्दविषयेषु एव जायते। तर्हि प्रथमं शब्दस्य आलोचनं करोति, चिन्तनं करोति इति प्रयोक्तुः रीतिः भवति। सा रीतिः श्रोतुः विषये अपि भवति। किं स्मरति? अरे, अहम् एतादृशं शब्दं पूर्वं श्रुतवान् अस्मि, एतस्य अर्थः एवम् अस्ति इति सः अर्थम् अवगच्छति। यदा वयं वदामः खलु, यदा भवतः परिचितः कोऽपि अत्र दृष्टः, स एव देवदत्तः पुनः काश्यां दृष्टः, अरे स सोऽयं देवदत्तः इति ज्ञानं भवति। सोऽयं देवदत्तः इति, सोऽयं देवदत्तः काश्यां दृष्टः। काशीगमनकाले कश्चन देवदत्तः दृष्टः, नागपुरम् आगतवन्तः भवन्तः, तदनन्तरं किञ्चित् कालानन्तरं सः देवदत्तः नागपुरे दृष्टः। तर्हि भवन्तः किं चिन्तयन्ति? अरे, सः अयं देवदत्तः काश्यां दृष्टः। एवमेव शब्दानां विषयेपि यदा अहं वदामि, अरे वदामि इति शब्दः मया श्रुतः, अहं जानामि एतस्य अर्थः कः इति, एवं भवति। एवं तस्य अवगमनं भवति। तर्हि तत्र सः अपि एवमेव चिन्तयति, अहं पूर्वम् एतादृशशब्दं श्रुतवान् अस्ति खलु, तर्हि तस्य शब्दस्य एषः अर्थः आसीत्, स एव अर्थः अत्रापि गृहीतव्यः इति भवतः अर्थम् अवगच्छति इति अर्थः। एषः शब्दः पूर्वं श्रुतः, तत्र एषः अर्थः तस्य आसीत्, स एव अर्थः इदानीमपि स्वीकर्तव्यः इति बोधः जायते। इति एवं बोधः यदा जायते, अर्थावगमनं भवति, तदा सः शब्दः नष्टः। तस्य कार्यं तावदेव अस्ति, तदेव विशेषणरूपेण इति वयम् उच्चारयामः। तर्हि शब्दश्रवणेन अर्थावगमनं भवति। तर्हि अर्थस्य विशेषणमस्ति शब्दः, अर्थस्य विशेषणमस्ति शब्दः। शब्दः विशेषणमस्ति। विशेषणस्य कः लाभः? विशेषणस्य उद्देशः नाम किम्? इतरव्यावृत्ति। इतरव्यावृत्ति अस्ति खलु। यदा वयं नीलवर्णस्य वस्त्रम् इति किमर्थं वदामः? बहवः वर्णाः
वर्णाः तत्र अन्य अन्य वस्त्राणि सन्ति ततः नीलवर्णः इति व्यावृत्ति नील इति एकव्यावृत्ति करोति अभिन्नं करोति विशेषणस्य नीलः इति विशेषणं तत्र नीलः इति विशेषणं नीलः पटः इत्युक्ते अन्य रक्तादिवर्णपटाः अन्यत्र सन्ति तस्मात् नीलवर्णपटस्य भेदः तदित एवमेवं बहवः शब्दाः सन्ति तस्मात् एतस्य शब्दस्य एषः अर्थः तर्हि एवं विशेषणानाम् उद्देशः एकम् अपरस्मात् भिन्नं दर्शयति यतश्च निर्धारणम् इति कारकप्रकरणं स्मरतु यतश्च निर्धारणं विशेषणानाम् उद्देशः निर्धारणमस्ति भिन्नं करोति इत्यर्थः विशेषणानां क्रियया सह सम्बन्धः न भवति पश्यतु रामः गच्छति सुन्दरः रामः गच्छति तर्हि रामः इति विशेष्यं सुन्दरः इति विशेषणं रामः इति विशेष्यं सुन्दरः इति विशेषणं तर्हि सुन्दरः रामः गच्छति इत्यत्र कस्य क्रियया सह अन्वयः भवति रामः गच्छति इति क्रियया सह अन्वयः भवति सुन्दरः इत्यस्य केन सह सम्बन्धः भवति रामः इत्यनेन सह सुन्दरः रामः गच्छति सुन्दरः गच्छति इति अर्थबोधः न भवति सुन्दरः कः गच्छति तर्हि सुन्दरः रामः गच्छति इति तत्र भवति तर्हि इत्युक्ते सुन्दरशब्दस्य क्रियया सह सम्बन्धः न भवति तद् रामशब्देन सह परम्परया सम्बन्धः भवति सो तत्र किमस्ति तत्र क्रियया सह सम्बन्धः नास्ति तेन कारणेन क्रियया सह सम्बन्धः नास्ति चेत् कार्यभाक्तुं नास्ति इत्यर्थः तस्य कार्यभाक्तुं नास्ति तेन किं भवति केवलम् अर्थः एव बुद्धौ तिष्ठति केवलम् अर्थः एव बुद्धौ तिष्ठति शब्दः न कारणं शब्दानां कार्यं केवलं विशेषणमिव विशेषणं विशेषं बोधयित्वा तद् निर्गच्छति कारण नीलत्वं नाम तद् केवलम् अन्यवर्णेभ्यः नीलवर्णं दर्शयित्वा तत् कार्यं समाप्तं भवति तस्य एवमेव शब्दाः अपि अर्थं बोधयित्वा स्वयं विरमन्ति तावदेव वक्तव्यमस्ति इदानीं एतावत् पर्याप्तमद्य तर्हि एकवारम् अन्वयं वदामि यथा प्रयोक्तुः बुद्धिः प्राक् बोधयितुमिष्टेषु शब्देषु एव प्रवर्तते एवं गृहीतॄणां प्रतिपत्तये कृतः व्यवसायः तेषु एव जायते इति तस्य अन्वयः एतावदेव वक्तव्यम् इदानीम् इतोपि अस्मिन् विषये कारिकाद्वयम् अस्ति अस्मिन् विषये तद् वयं सोमवासरस्य वर्गे पश्यामः एकवारं पठामः यथा प्रयोक्तु प्राग् बुद्धि शब्देष्वेव जायते शब्देषु प्रवर्तते शब्देषु क्षम्यतां व्यवसायो गृहीतॄणां एवं तेष्वेव जायते इदानीं वयम् अत्र समापयामः श्वः प्रातःकाले 7:30 व्याकरणवर्गे मिलामः तद्धितम्